नमस्ते प्रिय प्रेक्षकाः अत्र श्रीमद वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः षोडशतमश्लोकः अहमत्र पठामि। किं कर्म किम् अकर्मकेदि कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात्। अतः श्लोकस्य पदच्छेदः किं कर्म किम् अकर्म इति कवयः अपि अत्र मोहिताः तद् ते कर्म प्रवक्ष्यामि यद् ज्ञात्वा मोक्ष्यसे अशुभात्। अनन्तरं श्लोकस्य अन्वयः कर्म किम् अकर्म किम् इति अत्र कवयः अपि मोहिताः यद् ज्ञात्वा अशुभात् मोक्ष्यसे तद् कर्म ते प्रवक्ष्यामि। अन्ते श्लोकस्य सारांशश्च महाज्ञानिनः अपि कर्माकर्मविचिन्तने मोहिताः एव आसन्। यद् ज्ञात्वा अशुभात् मुक्तिं प्राप्नोति तद् कर्म अहं त्वाम् उपदिशामि इति भगवान् कृष्णः अर्जुनं प्रति उपदिशति। धन्यवादः।